गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु श्रीमहागणाधिपतये नमः श्रीमहासरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवापुंसस्तनोभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो बुद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवापुंसस्तनोभ्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु आपमापामपः सर्वाः अस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सहसञ्चस्करद्धिया वायुवश्वारश्रिपतयः मरीच्यात्मानो अद्रुहः देवीर्भुवनसुवरीः पुत्रवत्वाय मे सुता महानाम्नीर्महामानाः महसो महसस्वः देवीः पर्जन्यसुवरीः पुत्रवत्वाय मे सुता अपाश्न्युष्टिमपारक्षः अपाश्न्युष्टिमपारघम् अपाघ्रामवशावर्तिम् अपदेवीरितोहिता वज्रम् देवीरचितागुश्च भुवनम् देवसूवरीः आदित्यानिरितिम् देवीम् योनिनोध्वमुदीशत शिवा नश्यन्तमा भवन्तु दिव्या आपओषधयः सुमृळीका सरस्वती मा देव्योमसन्दृशी स्मृतिः प्रत्यक्षमैतिह्यम् अनुमानश्चतुष्टयम् एतैरादित्यमण्डलम् सर्वैरेव विधास्यते सूर्यो मरीचिमादत्ते सर्वस्माद्भुवनादधि तस्याः पाकविशेषेण स्मृतम् कालविशेषणम् अरीव प्रभवात् काचित् अक्षय्यास्यन्तते यथा तान्नद्योऽभिसमायन्ति सोरुः सती न निवर्तते एवम् नानासमुत्थानाः कालाः संवत्सरगुश्रिताः अणुषश्च महषश्च सर्वे समवयन्त्रितम् सतैः सर्वैः समाविष्टः ऊरुः सन्न निवर्तते अधिसंवत्सरम् विद्यात् तदेव लक्षणे अणुभिश्च महद्भिश्च समारूढः प्रदृश्यते संवत्सरः प्रत्यक्षेण नाधिसत्त्वः प्रदृश्यते पटरो विकृतः पिङ्गः एतद्वरुणलक्षणम् यत्रैतदुपदृश्यते सहस्रम् तत्र नीयते एकगुंहि शिरो नानामुखे कृत्स्नम् तदृदुलक्षणम् उभयतः सत्त्वेन्द्रियाणि जल्पितम् त्वे वदिह्यते शुक्लकृष्णे संवत्सरस्य दक्षिणवामयोः पार्श्वयोः तस्यैषा भवति शुक्रन्ते अन्यद्य ददन्ते अन्यदु विषुरूपे अहनीद्योरिवासि विश्वादिमाया अवधिस्वधावः भद्रादे पूषन्निहरातिरस्मृति नात्र भुवनम् न पूषा न पशवः नादित्यः संवत्सर एव प्रत्यक्षेण प्रियतमम् विद्यात् एतद्वै संवत्सरस्य प्रियतमगुम् रूपम् योऽस्य महानर्थ उत्पत्स्यमानो भवति इदम् पुण्यम् कुरुष्वेति समाहरणम् दद्यात् साकम् जानागुम् सप्रथमाहुरेकम् षडुद्यमादशयो देवजा इति तेषामिष्टानि विहितानि धामशः स्थात्रेरेतन्ते विकृतानि रूपशः को नु मर्या अमिथितः सखा सखायमब्रवीत् जहाको अस्मदीशते यस्तित्या च सखिविदपुं सखायम् अतस्य वाच्य विभागो अस्ति यदि पुं शृणोत्यलकपुं शृणोति न हि प्रवेद सुकृतस्य पन्थामिति ऋतुर्ऋतनानुद्यमानः विरणादाभिधावः षष्टिश्चत्रिपुंशका बल्गाः शुक्लकृष्णौ च शाष्टिकौ वस्त्रैर्जलदक्षः वसन्तो वसुभिः सह संवत्सरस्य सवितुः
वैशकः प्रथमस्मृतः अमूनादयतेत्यन्यान् अमोघुश्च परिरक्षतः एतावाचः प्रयुज्यन्ते यतैकतोपदिश्यते अभिधूर्मन्तोऽभिघ्नन्तमिमादेव विशेषणम् तु वक्ष्यामः ऋतूनान्तन्निबोधत शुक्लमासा रुद्रगणः ग्रीष्मेण वर्तते सः निजहन् पृथिवीम् सर्वाम् ज्योतिषा प्रदिख्येन सह विश्वरूपाणि भासा पुंसि आदित्यानान्निबोधत संवत्सरेणम् कर्मफलम् वर्षाभिर्ददता पुंसः अदुःखो दुःखचक्षुरिव पद्मापीत इव दृश्यते शीतेनाव्यथयन्निव रुरुदक्ष इव दृश्यते ह्लादयते ज्वलतश्चैव शाम्यतश्चास्य चक्षुषी या वै प्रजाभ्यगृह्यन्ते संवत्सरात्ताभ्यगृह्यन्ते याः प्रतिष्ठन्ति संवत्सरे ताः प्रतिष्ठन्ति वर्षाभ्य इत्यर्थः अक्षिदुःखोत्थितस्यैव विप्रसन्ने कनीलिके आन्ते चाद्गलन्नासी ऋभूनान्तन्निबोधत कनकाभानि वासा पुंसि अहतानि निबोधत अन्नमश्नीतमुज्मीत अहम्बोजीवनप्रदः एतावाचः प्रयुज्यन्ते शरद्यत्रोपदुष्यते अभिधोन्वन्तोऽभिघ्नन्त इव वातवन्तो मरुद्गणाः अमुतो जेतुमिषमुखमिव सन्नद्धाः सहददृशेः अपध्वस्तैर्मस्तिवर्णैरिव विशिखासः कपर्दिनः अक्रुद्धस्य योत्स्यमानस्य क्रुद्धस्येव लोहिनी हेमतश्चक्षुषी विद्यात् अक्षयोः क्षिपणोरिव दुर्भिक्षम् देवलोकेषु मनूनामुदकम् गृहे एतावाचः प्रवदन्तीः वैद्युतो यान्ति शैशिलीः ता अग्निः पवमाना अन्वैक्षरा इह जीविकामपरिपश्यन् तस्यैषा भवति इहेहवस्वतपसः मरुतः सूर्यप्रथः शर्म सप्रथा आवृणे अतिताम्राणि वासा पुंसि अष्टिवद्रिशदग्निजा विश्वे देवा विप्रहरन्ति अग्निजिह्वा असष्टता नैव देवो न मर्त्यः न राजा वरुणो विभुः नाग्निर्नेन्द्रो न पवमानः मातृक्कच्च न विद्यते दिव्यस्यैका धनुराग्निः पृथिव्यामपराश्रिता तस्येन्द्रोऽहम् विरूपेण धनुर्ज्यामच्छिनत्स्वयम् तदिन्द्रधनुरित्यज्यम् अभ्रवन्नेषु चक्षते एतदेव संयोर्बालहस्पत्यस्य एतद्रुद्रस्य धनुः रुद्रस्य क्लेव धनुराग्निः शिर उत्पिपेश स प्रभर्ग्यो भवतु वर्गेण यज्ञेन यजते रुद्रस्य शिरः प्रतिदधाति नैनगुम् रुद्र आरुको भवति य एवम् वेद अद्योर्ध्वाक्षोतिरश्चात् शिशिरः प्रदृश्यते नैव रूपम् न वासा पुंसि अचक्षुः प्रतिदृश्यते अन्योन्यम् तु न निर्गुस्रातः सरस्तद्देवलक्षणम् लोहितोक्षिशालशीर्ष्णिः सूर्यस्योदयनम् प्रति त्वङ्करोषिण्यञ्जलिकाम् त्वङ्करोषि निजानुकाम् निजानुकामेऽन्यञ्जलिका अमीवाचमुपासतामिति सर्वऋतवो नमन्ते मर्यादाकरत्वात् प्रपुरोधात् ब्राह्मण आप्नोति य एवम् वेद स खलु संवत्सर एकैः सेनानीभिः सह इन्द्राय सर्वान् कामानभिवारि सद्रप्सः तस्यैषा भवति अवद्रप्सो अघोषुमतीमतिष्ठतु यानः कृष्णो दशभिः सहस्रैः आवर्तमिन्द्रस्यध्मन्तम् उपस्मृतम् नृपणामथद्रामिति एतयैवेन्द्रः सदाहृत्या सह असुरान् परिपृष्यति पृथिव्यपुंसुमती तावन्भवस्त्रितः संवत्सरो दिवम् च नैवम् विदुषाचार्यान्ते वासिनौ अन्योन्यस्मै दृह्याता यो दृह्यति धृष्यते स्वर्गाल्लोकात् इति ऋतुमण्डलानि सूर्यमण्डलान्याख्यायिकाः अथ ऊर्ध्वपुंसनिर्वचनाः आलोकोऽभ्राजः पटरः पतङ्गः स्वर्णरो ज्योतिषीमानविभासः ते अस्मै सर्वे दिवमादति
ऊर्जन्दुहाना अनपस्फुरन्त इति कश्यपोश्रमः समहामेरुम् न जहाति तस्यैषा भवति यत्ते शिल्पम् कश्यपरोचनावतु इन्द्रियावत् पुष्कलम् चित्रभानो यस्मिन् सूर्या अर्पिताः सप्तसाकम् तस्मिन् राजानमधिविश्रयेममिति ते अस्मै सर्वे कश्यपा ज्योतिर्लभन्ते तान् सोमः कश्यपादभिर्धमति एवम् प्राणो जीवानीन्द्रियजीवानि सप्तशीर्षण्याः प्राणाः सूर्या इत्याचार्याः अवश्यमहमेतान् सप्तसूर्यानिति पञ्चकर्णो वात्स्यायनः सप्तकर्णश्च प्राक्षिः आनुश्रविक एव नो कश्यप इति उभो वेदयिते न हि शेकुर्महामेरुम् गन्तुम् अपश्यमहमेतत् सूर्यमण्डलम् परिवर्तमानम् गार्ग्यः प्राणत्रातः गच्छन्तमहामेरुम् एकम् चाजहतम् भ्राजपटलपतङ्गानि हने तिष्ठन्नातपन्ति तस्मादिहतप्त्रितपाः अमुत्रेतरे तस्मादिहारत्रितपाः तेषामेषा भवति सप्तसूर्यादिममनुप्रविष्टाः तानन्देति पथिभिर्दक्षिणावानो ते अस्मै सर्वे कृतमातपन्ति ऊर्जन्दुहाना अनपस्फुरन्त इति सप्तत्रियः सूर्या इत्याचार्याः तेषामेषा भवति सप्तदिशो नानासूर्याः सप्तहोतार ऋत्विजः देवादित्या ये सप्त तेभिः सोमाभिरक्षण इति तदप्याम्नायः बिभ्राज ऋतून् करोति एकैवावृता सहस्रसूर्यताया इति वै सम्पायनः तस्यैषा भवति यद्याव इन्द्रते शतकुं शतम् भूमिः उत स्युः नत्वा वज्रिन् सहस्रकुं सूर्याः अनुनजातमष्टरोदसी इति नानालिङ्गत्वा ऋतूनाम् नानासूर्यत्वम् अष्टौ तु व्यवसिता इति सूर्यमण्डलान्यष्टात ऊर्ध्वम् तेषामेषा भवति चित्रम् देवानामुदगादलीकम् चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षम् जगतस्तस्तु षष्ठेति क्वेदमभ्रन्निविशते क्वायगुं संवत्सरो मिथः क्वाहत्वेयम् देवरात्री क्वमासा ऋतवश्रिताः अर्धमासा मुहूर्ताः निमेषास्तुटिभिः सह क्वेमा आपो निविशन्ते यदीतो यान्ति सम्प्रति काला अप्सु निविशन्ते आपः सूर्ये समाहिताः अभ्राण्यवः प्रपद्यन्ते विद्युत्सूर्ये समाहिता अनवन्ने इमे भूमि इयम् चासौ च रोदसी हिग्गुस्विगत्रान्तराभूतम् येनेमे विधृते उभे विष्णुना विधृते भूमि विधिवत्सस्य वेदना इरावती धेनुमती विभूतम् सूर्यवसिनी मनुषेतशस्ये यष्टभ्राद्रोदसी विष्णवेते दातर्थपृथिवीमभितो मयूखैः किम् तद्विष्णोर्बलबाहुः कादीर्तिः किम् परायणम् एको यद्धारयद्देवः रेदती रोदसी उभे बालाद्विष्णोर्बलबाहुः अक्षराद्दीप्तिरुच्यते त्रिपदाद्धारयद्देवः यद्विष्णोरेकमुत्तमम् अग्नयो वायवश्चैव एतदस्य परायणम् पृच्छामि त्वा परम् मृत्युम् अवमम् मध्यमम् च तुम् लोकम् च पुण्यपापानाम् एतत्पृच्छामि सम्प्रति अमुमाहुः परम् मृत्युम् अवमानम् तु मध्यमम् अग्निरेवापमो मृत्युः चन्द्रमाश्चतुरुच्यते अनाभोगाः परम् मृत्युम् पापाः संयन्ति सर्वदा आभोगास्त्वेव संयन्ति यत्र पुण्यकृतो जनाः ततो मध्यममायन्ति चतुमग्निम् च सम्प्रति पृच्छामि त्वा पापकृतः यत्र यातयते यमः अन्नस्तद्ब्रह्मन् प्रब्रूहि यदि वेत्था सतो गृहान् कश्यपादुदिताः सूर्याः पापान्निर्घ्नन्ति सर्वदा रोदस्योरन्तर्देशेषु पत्रण्यस्यन्ते वासवैः ते शरीराः प्रपद्यन्ते यथा पुण्यस्य कर्मणः
अपाण्यपादकेशासः तत्र ते यो निजाजनाः मृत्वा पुनर्मृत्युमापद्यन्ते अद्यमानाः स्वकर्मभिः आशादिकाः कृमय इव ततः पूयन्ते वासवैः अपैतम् मृत्युञ्जयति य एवम् वेद स खलु वैवम् विद्ब्राह्मणः दीर्घश्रुतमो भवति कश्यपस्यातिथिः सिद्धगमनः सिद्धागमनः तस्यैषा भवति आयस्मिन् सप्तवासवाः रोहन्ति पूर्यारोहः ऋषिरः दीर्घश्रुतमः इन्द्रस्य घर्मो पृथिर्ति कश्यपः पश्यको भवति यत्सर्वम् परिपश्यतीति सौक्ष्म्यात् अथाग्नेरष्टपुरुषस्य तस्यैषा भवति अग्नेय सुपधाराये अस्मान् विश्वानि देववैराणि विद्वान् योध्यस्मज्जुहुरानमेनः भूयिष्ठान्ते नम मुक्तिम् विधेमेति अग्निश्च जातवैः यदक्षरम् भूतकृतम् विश्वे देवा उपासते महर्षिमस्य गोप्तारम् जमदग्निमकुर्वत जमदग्निराप्यायते छन्दोभिश्चतुरुत्तरैः राज्ञः सोमस्य तृप्तासः ब्रह्मणा वीर्यावता शिवानः प्रदिशो दिशः तच्छंयोरावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जिगातु भेषजम् षण्णो अस्तु द्विपदे षञ्चतुष्पदे सोमपा असोमपा इति व्याख्याताः सहस्रहृदयम् भूमिः परम् व्योम सहस्रवृत् अश्विना भुज्यूना सत्या विश्वस्य जगतस्पति जाया भूमिः पतिर्व्योम मिथुनन्ता अतुर्यथुः पुत्रो बृहस्पति रुद्रः सरमा इति स्त्रीपुमम् शुक्रम् वा मन्यद्यजतम् वा मन्यतु विषुरूपे अहनीद्यूरिवस्तः विश्वाभिमाया अवधस्पथावन्तौ भद्रावाम् भूषणा विहरातिरस्तु वासात्यौ चित्रौ जगतो निधानौ या वा भूमि चरतः सपुंसकायौ तावश्विना रासभाश्वाहम् मे शुभस्पति आगतगुम् सूर्यया सह त्युग्रोह भुज्युमश्विनोद मेघे रयिन्न कश्चिन्मबृहाम् अवाह तमोहधुर्नोभिरात्मन्वतीभिः अन्तरिक्षप्रभृभिरपोदकाभिः तिस्रः क्षपस्त्रिणः दिग्रजद्भिः नासत्या भुज्योहसुः पतङ्गैः समुद्रस्य धन्वन्नार्द्रस्य पारे त्रिभिरथैः शतवद्भिः शरश्वैः सवितारम् विदन्वन्तम् अनुबध्नादिशाम्बरः आपपूरुषम् वरश्चैव सवितारेतसो भवतु त्यगुम् सुतृप्तम् विदित्वैव बहु सोमगिरम् वशी अन्वेदुग्रोहक्रियान्तम् आयसूयान् सोमतृप्सुषु ससङ्ग्रामस्तमोद्योत्योतः वाचोगाः पिपातिवत् सदद्गोभिस्तवात्येत्यन्ये रक्षसानन्विताश्च ये अन्वेति परिवृत्यास्तः एवमेतौ स्थो अश्विना ते देव्युः पृथिव्योः अहरहर्गर्भम् दधाथे तयोरेतौ वत्सावहोरात्रे पृथिव्या अहः दिवोरात्रिः ता अभिसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ अग्निश्चादित्यश्च रात्रेर्वत्सः श्वेत आदित्यः अह्नोऽग्निः ताम्रो अरुणः ता अभिसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ वृत्रश्च वैद्युतश्च अग्नेर्वृत्रः वैद्युत आदित्यस्य ता अभिसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ उष्मा च नीहारश्च वृत्रस्योष्मा वैद्युतस्य नीहारः तौ तावेव प्रतिपद्येते सेयगुम् रात्रि गर्भिणी पुत्रेण संवसति तस्या वा एतदुल्बणम् यद्रात्रौ रश्मयः यथा गोर्गर्भिण्या उल्बणम् एवमेतस्या उल्बणम्
प्रजयिष्टुः प्रजया च पशुभिश्च भवति य एवम् वेद एतमुद्यन्तमपि यन्तम् चेति आदित्यः पुण्यस्य वत्सः अथ पवित्राङ्गिरसः पवित्रवन्तः परिवाजमासते विदेशाम् भद्रो अभिरक्षति व्रतम् महः समुद्रम् वरुणस्तिरोदधे धीरायुच्चे गुर्धरुणेश्वारभम् पवित्रम् ते विततम् ब्रह्मणस्पते प्रभुर्गात्राणि पर्येषि विश्वतः अतप्ततनोर्नरामो अष्टुते शुशासरिद्वहन्तस्तत्समाशरा ब्रह्मा देवानाम् असतः सद्येतदक्षुः ऋषयः सप्तात्रिश्चयतु सर्वे त्रयो अगस्त्यश्च नक्षत्रैः शङ्कृतो वसन् अथ सवितुष्यावाश्वस्या वृत्तिकामस्य अमीयवृक्षानीतास उच्चा नक्तन्तदुश्रेपुः चिद्दिवेयुः अदब्धानि वरुणस्य व्रतानि विचाकशच्चन्द्रमा नक्षत्रमेति तत्सवितुर्वरेण्यम् तत्सवितुर्वृणीमहे वयम् देवस्य भोजनम् श्रेष्ठम् सर्वधातमम् तुरम्भकस्य धीमहि अपागोहत सवितादृभीनो सर्वान् दिवो अन्धसः नक्तन्तान्यभवन् दृशे अस्त्यस्त्रा सम्भविष्यामः नाम नामैव नाम मे वपुंसकम्बुमागुस्त्रियस्मि स्थावरोऽस्म्यथ जङ्गमः यजेयक्षियष्टाहे च मया भूतान्ययक्षत पशवो मम भूतानि अनोबन्ध्योऽस्म्यहम् विभुः स्त्रियः सतीः ताहु मे पुपुंस आहुः पश्य दक्षन्वान्न विचेतदन्तः कविर्यः पुत्रः स इमाचिकेत प्रस्ताविजानात् स विदुः पिता सतु अन्धो मणिमविन्दतु तमनङ्गुलिरावयतु अग्रीवः प्रत्यमुञ्चतु तमजिह्वा असुष्टता ऊर्ध्वमूलमवाक्षाभम् वृक्षयो वेद सम्प्रति असदातु जनश्रद्धध्यात् मृत्युर्मामादयादितिः असितमूर्विदम् गीतम् वीणापणबलासितम् मृतम् जीवम् च यत्किञ्चित् अङ्गानि स्नेहविद्युततु अदृश्यद्दुसृश्यज्जायतु अस्माज्जाता मे मिथोचरन्नो पुत्रो निर्वृत्या वै देहः अचेता यश्चेतनः सतम् मणिमविन्दतु सोऽनङ्गुलिरावयतु सोऽग्रीवः प्रत्यमुञ्चतु सोऽजिह्वो असुष्टता नैतमृषम् विदित्वा नगरम् प्रविशेत् यदि प्रविशेत् विहोचयित्वा प्रविशेत् तत्सम्भवस्य व्रतम् आतमग्ने रथम् तिष्ठा एकाश्वमेकयोजनम् एकचक्रमेकधुरम् वादध्राजिगतिम् विभो हरिष्यति न व्यथते नास्याक्षो यातु सज्जति यश्वेतान् रोहितादुश्चाग्नेः रथे युक्त्वाधितिष्ठति एकया च दशभिश्च स्वभूते द्वाभ्यामिष्टये विपुंशत्या च विपुंशता च नियद्भिर्वाय विहता विमुञ्च आतनुष्व प्रतनुष्व उद्धमाधमसन्धमा आदित्ये चन्द्रवर्णानाम् गर्भमाधेहि यः पुमान् इतः सिक्तगुम् सूर्यगतम् चन्द्रमसेरसङ्कृति वारादञ्जनयाग्रेऽग्निम् य एको रुद्र उच्यते असङ्ख्याताः सहस्राणि स्मर्यते न च दृश्यते एवमेतन्निबोधत आमन्त्रेरिन्द्रहरिभिः याहि मयोररोमभिः मात्वा केचिन्निये मुरिन्नपाशिरः धन्देवताैः आमन्त्रेरिन्द्रहरिभिः यामि मयोररोमभिः मामा केचिन्निये मुरिन्नपाशिनः निधन्देवतानि अणुभिश्च महद्भिश्च निहृष्वेन समायुधैः कालेयहरित्वमापन्नैः इन्द्रायाहि सहस्रयुगो अग्निर्बिभ्राष्टिवसनः वायुश्वेतसिकदृकः संवत्सरो विशुवर्णैः नित्यास्ते रुचास्तव सुब्रह्मण्योगुम् सुब्रह्मण्योगुम् सुब्रह्मण्योम् इन्द्रागच्छ हरिवागच्छ मेधातिथेः मेषवृषणश्वस्य मेने पौरावस्कन्दिम् हर्यायैकारा कौशिकब्राह्मण गौतमब्रुवाण अरुणाश्वा इहागताः वसवः पृथिवीक्षितः अष्टौ दिग्वाससोऽग्नयः अग्निश्च जातवेदाश्चेत्येते ताम्राश्वास्ताम्ररथाः ताम्रवर्णास्तथासिताः
दण्डहस्ताः इतो रुद्राः पराङ्गताः उक्तगुस्थानम् प्रमाणम् च पुरहिता बृहस्पतिश्च सविता च विश्वरूपैरिहागता रथेनोदकवर्त्मना अप्सुषा इगतद्वयोः उक्तो वेषो वासा पुंसि च कालाभयमानामितः प्रतीज्या वासात्या इत्यश्विनोः कोऽन्तरिक्षे शब्दम् करोतीति वासिष्ठो रोहिणो मीमागुंसाञ्चक्रे तस्यैषा भवति वाश्रेव विद्युदिति ब्रह्मण उदरणमसि ब्रह्मण उदीरणमसि ब्रह्मण आस्तरणमसि ब्रह्मण उपस्तरणमसि अपक्रामदगर्भिण्यः अष्टयोन्यष्टपुत्रम् अष्टपदितमन्तरिक्षम् अहं वेदन मे मृत्युः अजामृत्युरगाहतु अष्टयोनोष्टपुत्राम् अष्टपुत्रीमोन्दिवम् अहं वेदन मे मृत्युः अजामृत्युरगाहतु सुत्रामाणं महीमूषु अतिथिर्द्योरितिरन्तरिक्षम् अतिथिर्माता सविता सुपुत्रः विश्वे देवा अतिथिपञ्चजनाः अतिथिर्जातमतिथिर्जयत्वम् अष्टो पुत्रासो अतिथेः ये जातास्तन्नः परि देवान् उपप्रैत् सप्तभिः परामार्तान्नमास्यतु सप्तभिः पुत्रैरतिथिः उपप्रैत् पूर्वीयुगम् प्रजाये मृत्युरेततु परामार्तान्नमाघदतिः तान् उत्क्रमिष्यामः मित्रश्च वरुणश्च आदाचरार्यमा च अंशश्च भगश्च इन्द्रश्च वासुवायुश्चेत्येते अहं ब्रह्मजिज्ञानं प्रजतिपदमिति ब्रह्मप्राजापत्यः अथ पुरुषः सप्तपुरुषः यथा स्थानं गर्भिण्यः योऽसुतपन्नुजेति सर्वेषां भूतानां प्राणानादायोदेति मामे प्रजायामा पशूनां मामम प्राणानादायोदगाः असौयोस्तमेति सर्वेषां भूतानां प्राणानादायास्तमेति मामे प्रजायामा पशूनां मामम प्राणानादायास्तङ्गाः असौय आपूर्यति सर्वेषां भूतानां प्राणैरापूर्यति मामे प्रजायामा पशूनां मामम प्राणैरापूरिष्ठाः असौयो पक्षीयति सर्वेषां भूतानां प्राणैरपक्षीयति मामे प्रजायामा पशूनां मामम प्राणैरपक्षेष्ठाः अमूनि नक्षत्राणि सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च मामे प्रजायामा पशूनां मामम प्राणैरपप्रसर्पनमोत्सर्पत इमे मासाश्चार्धमासाश्च सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च मामे प्रजायामा पशूनां मामम प्राणैरपप्रसर्पनमोत्सर्पत यजमनसः सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च मामे प्रजायामा पशूनां मामम प्राणैरपप्रसर्पनमोत्सर्पत अयगुं संवत्सरः सर्वेषां भूतानां प्राणैरपप्रसर्पति चोत्सर्पति च मामे प्रजायामा पशूनां मामम प्राणैरपप्रसर्पनमोत्सर्प इदमः सर्वेषां भूतानां प्राणैरपप्रसर्पति चोत्सर्पति च मामे प्रजायामा पशूनां मामम प्राणैरपप्रसर्पनमोत्सर्प इयगुं रात्रिः सर्वेषां भूतानां प्राणैरपप्रसर्पति चोत्सर्पति च मामे प्रजायामा पशूनां मामम प्राणैरपप्रसर्पनमोत्सर्प ॐ भूर्भुवः स्वः एतद्वो मिथुनं मानो मिथुनगुं रेभवम् आदित्यस्याष्टपुरुषस्य वसूनामादित्यानागुस्थाने स्वतेजसा भानि रुद्राणामादित्यानागुस्थाने स्वतेजसा भानि आदित्यानामादित्यानागुस्थाने स्वतेजसा भानि सतागुं सत्यानाम् आदित्यानागुस्थाने स्वतेजसा भानि अभिधून्वतामभिघ्नताम् पातवताम् मरुताम् आदित्यानागुस्थाने स्वतेजसा भानि विश्वेषाम् देवानामादित्यानागुस्थाने स्वतेजसा भानि विश्वेषाम् देवानाम् आदित्यानागुस्थाने स्वतेजसा भानि संवत्सरस्य सवितुः आदित्यस्य स्थाने स्वतेजसा भानि ॐ भूर्भुवः स्वः रश्मयो वो मिथुनं मानो मिथुनगुं रीढ्वम् आरोगस्य स्थाने स्वतेजसा भानि भ्राजस्य स्थाने स्वतेजसा भानि पटलस्य स्थाने स्वतेजसा भानि पतङ्गस्य स्थाने स्वतेजसा भानि
स्वर्णरस्य स्थाने स्वदेजसाभानि ज्योतिषीमतस्य स्थाने स्वदेजसाभानि विभासस्य स्थाने स्वदेजसाभानि कश्यपस्य स्थाने स्वदेजसाभानि ॐ भूर्भुवस्वः आपो गोमिथुनं मानो मिथुनगुं रीढ्वम् अथवा योरेकादश पुरुषस्येकादश स्त्रीकस्य प्रभ्राजमानानागुं रुद्राणागुस्थाने स्वदेजसाभानि यवदातानागुं रुद्राणागुस्थाने स्वदेजसाभानि वासुदेवैद्युतानागुं रुद्राणागुस्थाने स्वदेजसाभानि रजतानागुं रुद्राणागुस्थाने स्वदेजसाभानि परुषाणागुं रुद्राणागुस्थाने स्वदेजसाभानि श्यामानागुं रुद्राणागुस्थाने स्वदेजसाभानि कपिलानागुं रुद्राणागुस्थाने स्वदेजसाभानि अतिलोहितानागुं रुद्राणागुस्थाने स्वदेजसाभानि ऊर्ध्वानागुं रुद्राणागुस्थाने स्वदेजसाभानि अपपतन्तानागुं रुद्राणागुस्थाने स्वदेजसाभानि वैद्युतानागुं रुद्राणागुस्थाने स्वदेजसाभानि प्रभ्राजमानीनागुं रुद्राणीनागुस्थाने स्वदेजसाभानि व्यवरातीनागुं रुद्राणीनागुस्थाने स्वदेजसाभानि वासुकिवैद्युतीनागुं रुद्राणीनागुस्थाने स्वदेजसाभानि रजतानागुं रुद्राणीनागुस्थाने स्वदेजसाभानि परुषाणागुं रुद्राणीनागुस्थाने स्वदेजसाभानि श्यामानागुं रुद्राणीनागुस्थाने स्वदेजसाभानि कपिलानागुं रुद्राणीनागुस्थाने स्वदेजसाभानि अतिलोहितीनागुं रुद्राणीनागुस्थाने स्वदेजसाभानि ऊर्ध्वानागुं रुद्राणीनागुस्थाने स्वदेजसाभानि अवपतन्तीनागुं रुद्राणीनागुस्थाने स्वदेजसाभानि वैद्युतीनागुं रुद्राणीनागुस्थाने स्वदेजसाभानि ॐ भूर्भुवस्वः रूपाणि वो मिथुनं मानो मिथुनगुं रीढ्वम् अथाग्नेरष्टपुरुषस्य अग्नेः पूर्वदिश्यस्य स्थाने स्वदेजसाभानि जातवेदस उपदिश्यस्य स्थाने स्वदेजसाभानि समोचो दक्षिणदिश्यस्य स्थाने स्वदेजसाभानि अजिलाप्रभव उपदिश्यस्य स्थाने स्वदेजसाभानि वैश्वानरस्य परदिश्यस्य स्थाने स्वदेजसाभानि नर्यापस उपदिश्यस्य स्थाने स्वदेजसाभानि नर्गिरातसौकर्दिश्यस्य स्थाने स्वदेजसाभानि विसर्पिण उपदिश्यस्य स्थाने स्वदेजसाभानि ॐ भूर्भुवस्वः दिशो गोमिथुनं मानो मिथुनगुं रीढ्वम् दक्षिणपूर्वस्यां दिशि विसर्पी नरकः अस्मान्नः परिपाहि दक्षिणापरस्यां दिशि विसर्पी नरकः अस्मान्नः परिपाहि उत्तरपूर्वस्यां दिशि विषादी नरकः अस्मान्नः परिपाहि उत्तरापरस्यां दिशि विषादी नरकः अस्मान्नः परिपाहि आयस्मिन् सप्तवासवान्द्रियाणि शतक्रतविद्येते इन्द्रघोषावो वसुभिः पुरस्तादुपदधताम् मनोजवसोमः पितृभिर्दक्षिणत उपदधताम् प्रचेतावो रुद्रैः पश्चादुपदधताम् विश्वकर्मा व आदित्यैरुत्तरत उपदधताम् त्वष्टावो रूपैरुपरिष्टादुपदधताम् संज्ञानम् वः पश्चादिति आदित्यः सर्वोऽग्निः पृथिव्याम् वायुरन्तरिक्षे सूर्यो दिवि चन्द्रमा दिक्षु नक्षत्राणि स्वलोके एवाह्येव एवाह्यग्ने एवाहि वायो एवाहि इन्द्र एवाहि पूषन् एवाहि देवाः आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सहसञ्च स्करद्धिया वायुवश्वारश्मिमतयः मरीत्स्यात्मानो अद्रुहः देवीर्भुवनसूवरीः पुत्रवत्वाय मे सुता महानाम्नेर्महामानाः महसो महसस्वः देवीः पर्जन्यसूवरीः पुत्रवत्वाय मे सुता अपाश्निष्णिमपारक्षः अपाश्निष्णिमपारघम् अपाघ्रामपसावर्तिम् अपदेवीरितोहिता वज्रम् देवीर्जीतागुश्च भुवनम् देवसूवरीः आदित्यानिरितिम् देवीम् योनिनोर्ध्वमुदीशता भद्रम् कर्णेभिः शृणुयाम देवाः भद्रम् पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनूभिः यशेम देवहितम् यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः
स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागुं शतधाहि समाहितासो सहस्रधायसम् शिवा नश्यन्तमा भवन्तु दिव्या आपओषधयः सुरुटीका सरस्वती माते व्योमसन्दुषी योपाम् पुष्पम् वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपाम् पुष्पम् पुष्पवान् प्रजावान् पशुमान् भवति य एवम् वेद योपामायतनम् वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्ने आयतनम् वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवम् वेद योपामायतनम् वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनम् वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवम् वेद योपामायतनम् वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपद आयतनम् वेद आयतनवान् भवति आपो वा अमुष्यतपद आयतनम् आयतनवान् भवति य एवम् वेद योपामायतनम् वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनम् वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवम् वेद योपामायतनम् वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनम् वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवम् वेद योपामायतनम् वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनम् वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवम् वेद योपामायतनम् वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनम् वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवम् वेद यो सुनाभम् प्रतिष्ठिताम् वेद प्रत्येव तिष्ठति इमे वै लोका अप्सु प्रतिष्ठिताः तदेशाभ्यनोक्ता अपागुम्रसमुदयगुम् सन् सूर्ये शुक्रगुम् समावृतम् अपागुम्रसस्य यो रसः तम् वो गृह्णाम्युत्तममिति इमे वै लोका अपागुम्रसः ते मुष्मिन्नादित्ये समावृताः जानुदग्निमुत्तरवेदीम् खात्वा अपाम् पूरयित्वा गुल्फदघ्नम् पुष्करवर्णैः पुष्करवर्णैः पुष्करैस्तसग्रस्तीर्या तस्मिन् विहायसे अग्निम् प्रणीयोपसमाधाय ब्रह्मवादिनो वदन्ति कस्मात् प्रणीतेयमग्निश्चीयते सा प्रणीतेयमप्सुह्ययम् चीयते असौ भुवनेऽप्यनाहिताग्निरेताः तमभिल एता अभीष्टका उपधारि अग्निहोत्रे दर्शपूर्णमासयोः पशुबन्धे चातुर्मास्येषु अथो आहुः सर्वेषु यज्ञक्रतुष्विधि एतद्धस्म वा आहुष्यण्डिलाः कमग्निम् चिनुते सत्रियमग्निम् चिन्वानः संवत्सरम् प्रत्यक्षेण कमग्निम् चिनुते सावित्रमग्निम् चिन्वानः मममादित्यम् प्रत्यक्षेण कमग्निम् चिनुते नाचिकेतमग्निम् चिन्वानः प्राणान् प्रत्यक्षेण कमग्निम् चिनुते चातुर्होत्रिणमग्निम् चिन्वानः ब्रह्म प्रत्यक्षेण कमग्निम् चिनुते वैश्वसृजमग्निम् चिन्वानः शरीरम् प्रत्यक्षेण कमग्निम् चिनुते उपानुवाक्यमाशुमग्निम् चिन्वानः इमान् लोकान् प्रत्यक्षेण कमग्निम् चिनुते इमारुणके
हेतुकमग्निम् चिन्वान इति य एवासौ इतश्चामुतश्चाव्यतीपाति तमिति योऽग्नेर्मिथुया वेद मिथुनवान् भवति आपो वा अग्नेर्मिथुनाः मिथुनवान् भवति य एवम् वेद आपो वा इदमासंस्थलिलमेव स प्रजापतिरेव पुष्करवर्णे समभवतु तस्यान्तर्मनसि कामः समवर्तत इदमुं सृजेयमिति तस्माद्यत्पुरुषो मनसाभिगच्छति तद्वाचा वदति तत्कर्मणा करोति तदेषाभ्यनोक्ता कामस्तदग्रे समवर्तताधि मनसो रेतः प्रथमं यदासीत् सतो बन्धुमसति निरविन्दन् हृदि प्रदिश्य कवयो मनीषेति उपैनन्तदुपनमति यत्कामो भवति य एवं वेद सतपो तप्यत सतपस्तप्त्वा शरीरमधूनुत तस्य जन्म पुंसमासीत् ततोर्णाकेतवो वातरशरारुषज उदतिष्ठन् येन खाः ते वैखानसाः ये बालाः ते बालखिल्याः यो रसः सोपाम् अन्तरतः कूर्मम् भूतकुं सर्पन्तम् अब्रवीत् मम वै त्वम् पुंसा समभूत् नेत्यब्रवीत् पूर्वमेवानिहासमिति तत्पुरुषस्य पुरुषत्वम् सहस्रशीर्षा पुरुषः सहस्राक्षसहस्रपात् भूत्वोपतिष्ठतु तमब्रवीत् त्वम् वै पूर्वं समभूः त्वमिदम् पूर्वः कुरुष्वेति स इद आदायापः अञ्जलिना पुरस्तादुपादधात् एवाह्येवेति तत आदित्य उदतिष्ठतु सा प्राचीदिको अथार्णकेतुर्दक्षिणत उपादधात् एवाह्यग्न इति ततो वा अग्निरुदतिष्ठतु सा दक्षिणादिको अथार्णकेतुः पश्चादुपादधात् एवाहिवायो इति ततो वायुरुदतिष्ठतु सा प्रतीचीदिको अथार्णकेतुरुत्तरत उपादधात् एवाहीन्द्रेति ततो वा इन्द्र उदतिष्ठतु सोऽधीचीदिको अथार्णकेतुर्मध्य उपादधात् एवाहिपूषन्निति ततो हि पूषोदतिष्ठतु सेयन्दिको अथार्णकेतुरुपरिष्टादुपादधात् एवाहि देवा इति ततो देवमनुष्याः पितरः गन्धर्वाः सरसश्चोदतिष्ठन् सोऽर्धादिको या विप्रुषो विपरापतन् ताभ्योऽसुरा रक्षागुंसि पिशाचाश्चोदतिष्ठन् तस्मात्ते पराभवन् विप्रभ्यो विदे समभवन् तदेषाभ्यनोक्ता आपो हयद्बृहतीर्गर्भमायन् रक्षन्दधाना जनयन्ति स्वयम्भुम् तत इमेध्यसृज्यन्त सर्गाः अभ्यो वा इदमुं समभूत् तस्मादिदगुं सर्वं ब्रह्म स्वयम्भुरिति तस्मादिदगुं सर्वगुं शिखरमिवाध्रुवमिवाभवतु प्रजापतिर्वावदतु आत्मनात्मानं विधाय तदेवानुप्राविशतु तदेषाभ्यनोक्ता विधाय लोकान् विधाय भूतानि विधाय सर्वाः पुरुषो दिशश्च प्रजापतिप्रथमजातस्य आत्मनात्मानमभिसंनिवेशेति सर्वमेवेदमात्मा सर्वमवरुध्य तदेवानुप्रविशति एवं वेद चतुष्टय्य आपो गृह्णाति चत्वारि वा अपागुं रूपाणि मेघो विद्युत् सरलिर्वृष्टिः तान्येवावरुन्धे आतपतिपश्या गृह्णाति ताः पुरस्तादुपदधाति एवा वै ब्रह्मवर्चस्या आपः मुखत एव ब्रह्मवर्चसमवरुन्धे तस्मान्मुखतो ब्रह्मवर्चसितरः कूप्या गृह्णाति ता दक्षिणत उपदधाति एता वै तेजस्विनीरापः तेज एवास्य दक्षिणतो दधाति तस्माद्दक्षिणोर्धस्तेजस्वितरः सा परा गृह्णाति ताः पश्चादुपदधाति प्रतिष्ठिता वै स्थावराः पश्चादेव प्रतिष्ठति वहन्तीर्गृह्णाति ता उत्तरत उपदधाति ओजसा वा एता वहन्तीरिवोद्गतीरिवा कूजतीरिव धावन्ति ओज एवास्योत्तरतो दधाति तस्मादुत्तरोर्ध ओजस्वितरः सम्भार्या गृह्णाति तामध्य उपदधाति इयं वै सम्भार्याः अस्यामेव प्रतिष्ठति पल्वल्या गृह्णाति ता उपरिष्टादुपादधाति असौ वै पल्वल्याः
अमुष्यामेव प्रतिष्ठति दिक्षुपदधाति दिक्षु वा आपः अन्नं वा आपः अद्यो वा अन्नं जायते यदेवाद्योऽन्नं जायते तदवरुन्धे तं वा एतमरुणाख्येतमो वादर्शना ऋषयो चिन्वन् तस्मादारुणकेतुकः तदेशाभ्यनोक्ता केतवो अरुणाश्च ऋषयो वादर्शनाः प्रतिष्ठागुं शतथा हि समाहितासो सहस्रधाय समिति शतश्चैव सहस्रशः प्रतिष्ठति य एवमग्निं चिनुते यौचेन मेनं वेद जानुदग्निमुत्तरवेदीं ख्यात्वा अपापूरयति अपागुं सर्वत्वाय पुष्करपर्णगुं रुक्मं पुरुषमित्युपदधाति तपो वै पुष्करपर्णम् सत्यगुं रुक्मः अमृतं पुरुषः एतावद्भावास्ति यावदेततो यावदेवास्ति तदवरुन्धे पूर्वमुपदधाति अपामेवमेधमवरुन्धे अथो सर्गस्य लोकस्य षष्ट्यै आपमापामपः सर्वाः अस्मादस्मादितोमुदः अग्निर्वायुश्च सूर्यश्च सहसञ्चस्करद्धिजा इति वायुवश्वारश्मिपतयः लोकम् प्रणच्छिद्रम् पृण यास्तिस्रः परमजाः इन्द्रघोषाभो वसुभिरेवाक्येवेति पञ्चशिरय उपदधाति पान्तोऽग्निः यावानेवाग्निः तन्चिनुते लोकम् प्रणयाद्वितीयामुपदधाति पञ्चपदा वै विराट् तस्या वा इयम् पादः अन्तरिक्षम् पादः योः पादः दिशः पादः परोरजाः पादः विराज्येव प्रतिष्ठति एतमग्निं चिनुते य उचेन देवं वेद अग्निं प्रणीयोपसमाधाय तमभित एता अभीष्टका उपदधाति अग्निहोत्रे वर्षपूर्णमासयोः पशुरन्धे चातुर्मास्येषु अथो आहुः सर्वेषु यज्ञक्रतुष्विति अस्माहारुणस्वायम्भुवः सावित्रः सर्वोऽग्निरित्यनुषङ्गम् मन्यामहे नानावा एतेषाम् वीर्याणि कमग्निं चिनुते क्षत्रियमग्निं चिन्वानः कमग्निं चिनुते सावित्रमग्निं चिन्वानः कमग्निं चिनुते नाचिकेतमग्निं चिन्वानः कमग्निं चिनुते चातुर्होत्रियमग्निं चिन्वानः कमग्निं चिनुते वैश्वसृजमग्निं चिन्वानः कमग्निं चिनुते उपमानुवाक्यमाशुमग्निं चिन्वानः कमग्निं चिनुते इममारुणकेतुकमग्निं चिन्वान इति वृषा वा अग्निः वृषाणौ सग्रस्थालयेत् हन्येतास्य यज्ञः तस्मान्नानुषज्यः सोत्तरवेदिषु क्रतुषु चिन्वीत उत्तरवेद्यागुह्यग्निश्चीयते प्रजाकामश्चिन्वीत प्राजापत्यो वा एषोऽग्निः प्राजापत्याः प्रजाः प्रजावान् भवति य एवं वेद पशुकामश्चिन्वीत संज्ञानं वा एतत्पशूनां यदापः पशूनामेव संज्ञाने किञ्चिनुते पशुमान् भवति य एवं वेद वृष्टिकामश्चिन्वीत आपो वै वृष्टिः पर्जन्यो वर्षिको भवति य एवं वेद आमयापि चिन्वीत आपो वै भेषजम् भेषजमेवास्मै करोति सर्वमायुरेति अभिजरग्रश्चिन्वीत वज्रो वा आपः वज्रमेव भ्रातृव्येभ्यः प्रहरति शृणुरयेणम् तेजस्कामो यशस्कामः ब्रह्मवर्चसकामः स्वर्गकामश्चिन्वीत एतावद्वास्ति यावदेततो यावदेवास्ति तदवरुन्धे तस्यैतद्व्रतम् वर्षदिनधावेत् अमृतं वा आपः अमृतस्यान्तरित्यै नाप्सोत्रपुरीशम् कुर्यात् न निष्ठीवेत् न विभसनस्नायात् गुह्यो वा एषोऽग्निः एतस्याग्नेरवनिदाहाय न पुष्करपर्णानि हिरण्यं वा धितिष्ठेत् एतस्याग्नेरभ्यारोहाय न कूर्मस्याश्नीयात् नोदकस्याघातुकान्येन मोदकानि भवन्ति अघातुका आपः य एतमग्निं चिनुते य उचैनमेवं वेद इमानुका
अस्माकम् भुवनासीषधेव इन्द्रश्च विश्वे च देवाः यज्ञम् च नस्तन्वम् च प्रजाम् च आदित्येरिन्द्रः सहसीषधातु आदित्येरिन्द्रः सगणो मरुद्भिः अस्माकम् भूत्वपिता तनूनाम् आप्लवस्व प्रप्लवस्व आण्डीभव जमामुहुः सुखादीन् दुःखनिधनाम् प्रतिमुञ्चस्व स्वाम् पुरम् मरीचयस्वायम् भुवाः ये शरीराण्यकल्पयन् ते ते देहम् कल्पयन्तु आचरेक्ष्यास्मदीर्षतु उत्तिष्ठतमा स्वप्ता अग्निविच्छध्वम् भारताः राज्ञः सोमस्य तृप्तासः सूर्येण सविदोषसः युवा सुवासाः अष्टाचक्रानवद्वारा देवानाम् पूरयोध्या तस्यामुम् हिरण्मयः कोशः सर्गो लोको ज्योतिषावृतः यो वैताम् ब्रह्मणो वेद अमृतेनावृताम् पुरीम् तस्मै ब्रह्मज ब्रह्मा च आयुक्कीर्तिम् प्रजाम् ददुः विभ्राजमानागुम् हरिणीम् यशसा सम्भरीवृताम् पुरगुम् हिरण्मयीम् ब्रह्मा विवेशा पराजिता पराङ्गेत्यज्यामयी पराङ्गेत्यनाशकी याजापुत्रजान्वेति विद्वान् देवासुरानुभयान् यत्कुमारी मन्त्रयते यद्योषिद्यत्परिव्रता अरिष्टं यत्किञ्च क्रियते अग्निस्तदनुवेधति अश्रुदासश्रुदासश्च यज्वानो येऽप्ययज्वनः स्वर्यन्तो नापेक्षन्ते इन्द्रमग्निं च ये विदुः सिगता इव संयन्ति रश्मिभिः समुदीरिताः अस्माल्लोकादमुष्माच्च ऋषिभिरधात् पुष्टिभिः अपेतवीतमित सर्पदातः ये त्रस्तपुराणा ये च नूतनाः अहोभिरग्भिरक्तुभिर्व्यक्तम् यमो ददात्ववसानमस्मै द्रुमणन्तु नृपात्वर्यः अदृष्टा ये चतुष्टयाः कुमारीषु कनीनीषु जारिणीषु च ये हिताः रेतः पीता आण्डपीताः अङ्गारेषु च ये हुताः उभयान् पुत्रपौत्रकान् युवेहम् यमराजगान् शतमिन्नु शरदः अदो यद्ब्रह्मविलभम् पितॄणाम् च यमस्य च वरुणस्याश्विनोरग्नेः मरुताम् च विहायसाम् कामप्रयवणम् मे अस्तु सत्येवास्मि सनातनः इति नागो ब्रह्मश्रवो नायोधनम् पुत्राणापो देवी निहाहिता विशीर्ष्णीम् कृध्वशीर्ष्णीम् च अपेतो निर्विमुहतः परिबाधगुश्वेतकुक्षम् विजङ्घपुंसफलोदरम् समानवास्यायसः अग्ने नाशय सन्दृशः ईर्ष्यासूये बुभुक्षाम् मन्यम् कृत्याम् च वीथे रथेन पिपुंषितावता अग्ने नाशय सन्दृशः पर्जन्याय प्रगायत दिवस्पुत्राय मेधुषे स नो यवसमिच्छतु इदम् वदः पर्जन्याय स्वराधे हुतो अस्त्वन्तरम् तद्युजोता वयोभूर्वादो विश्वकृष्टयः सन्त्वस्मे सुविप्पला ओषधीर्देवगोपाः यो गर्भमोषधीनाम् गवान् कृणोत्यर्वताम् पर्जन्यः पुरुषीणाम् पुनर्मानैतीन्द्रियम् पुनरायुः पुनर्भगः पुनर्ब्राह्मणमेतुवा पुनर्द्रविणमेतुवा यन्मेद्यरेतः पृथिवीमस्कानो यदोषधीरप्यसरभ्यलापः इदम् तत्पुनरागते दीर्घायुत्वाय वर्चसे यन्मेरेतः प्रसिच्यते यन्माजायते पुनः तेन मामृतम् कुरु तेन सुप्रजसम् कुरु अभ्यस्तिरोधाजायत तव वैश्रवणस्वदा तिरोधेहि सपत्नान्नः ये अपोष्यन्ति केचन त्वाष्ट्रीम् मायाम् वैश्रवणः रथगुंसहस्रवन्धुलम् पुरुश्चक्रगुंसहस्राश्वम् आस्थायायारिणो बलिम् यस्मै भूतानि बलिमावहन्ति धनम् गावो हस्ति हिरण्यमश्वान् असामसुमतो यज्ञस्य श्रियम् बिभ्रतोऽन्नमुखीम् विराजम् सुदर्शने चक्रौञ्चे च नैनागे च महावीरौ सतद्वाट्टारगमन्ता सुमुहार्यन्नगरन्तव इति मन्त्राः कल्पोत ऊर्ध्वम् यदि बलिमुम् हरेतु हिरण्यनाभये विदुतये कुबेरायायम् बलिः सर्वभूताधिपतये नम इति अथ बलिमुम् हृत्वापतिष्ठेत क्षत्रम् क्षत्रम् वैश्रवणः ब्राह्मणा वै
यद्गुस्मः नमस्ते अस्महायुंसीः अस्मात् प्रविश्यान्नमद्धीति अथ तमग्निमादधीता यस्मिन्नेतत्कर्म प्रयुञ्जीता तिरोधा भूः तिरोधा भुवः तिरोधा स्वः तिरोधा भूर्भुवः स्वः सर्वेषां लोकानामाधिपत्ये सीदेति अथ तमग्निविन्धीता यस्मिन्नेतत्कर्म प्रयुञ्जीता तिरोधा भूः स्वाहा तिरोधा भुवः स्वाहा तिरोधा स्वः स्वाहा तिरोधा भूर्भुवः स्वाहा यस्मिन्नस्य काले सर्वाहुतिरुमला भवेयुः अभिब्राह्मणमुखीनाः तस्मिन्नन्नकाले प्रयुञ्जीता परसुप्तजनाद्वेपि आत्मप्रमाद्यन्तमाध्यापयेत् सर्वार्थाः सिद्ध्यन्ते एवं वेद शुद्धन्निदमजानताम् सर्वार्थाः सिद्ध्यन्ते यस्य विभागो भ्राता ममान्तरहृदये श्रितः तस्मा इममग्रपिण्डं जुहोमि समेऽर्थान्मा विदधीत् मयि स्वाहा राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागुंशतथा हि समाहितासो सहस्रधायसम् शिवानश्यन्तमा भवन्तु दिव्या आपौषधयः सुमृडीका सरस्वती मा देव्यो वसन्दृशी संवत्सरमेतद्व्रतं चरेत् द्वौ वा मासौ नियमः समासेन तस्मिन् नियमविशेषाः कृषवणपुरगोपस्पृशि चतुर्थकालपानभक्तः स्यात् आहर्वाभैक्षमश्नीयात् औदुम्बरेभिः समिद्भिरग्निं हरिचरेत् पुनर्मामेत्विन्द्रियमित्येतेनानुवाकेन उद्धृतपरिपूताभिरद्भिः कार्यं कुर्वीता असञ्चयवान् अग्नये वायवे सूर्याय ब्रह्मणे प्रजापतये चन्द्रमसे नक्षत्रेभ्यः ऋतुभ्यः संवत्सराय वरुणायारुणायेतिर्व्रतहोमाः प्रवर्ग्यवदादेशः अरुणाकाण्डऋषयः अरण्ये धीजीरन् भद्रं कर्णेभिरिद्वे जपित्वा महानाम्नीभिरुदगं सर्गस्पर्श्य साचार्यो दद्यात् शिवानश्यन्तमेत्योषधीरालभते सुमृडीकेति भूमिम् एवमपवर्गे धेनुर्दक्षिणा वटुं संवासश्च क्षौमम् अन्यद्वा शुक्लम् यथा शक्ति वा एवग्स्वाध्यायधर्मेण अरण्ये धीरीता तपस्वी पुण्यो भवति तपस्वी पुण्यो भवति भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवापुंसस्तनूभिः यशेम देवभिर्यमायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 आदित्यो वा एष एतन्मण्डलं तपति तत्रदारुजस्तदृजा मण्डलमोऽसर्चाल्लोकोऽथय एष एतस्मिन्मण्डलेऽर्चिषितानि सामानि ससाम्नाल्लोकोऽथय एष एतस्मिन्मण्डलेऽर्चिषि पुरुषस्तानि यजोगुंषि सयजुषा मण्डलमोऽसयजुषाल्लोकस्यैषा त्रय्येव विद्यातपति य एषोऽन्तरादित्ये हिरण्मयः पुरुषः आदित्यो वै तेज ओजो बलं यशश्चक्षुश्रोत्रमात्मा मनो मन्युर्मनुर्मृत्युः सत्यो मित्रो वायुराकाशः प्राणो लोकपालः कः किं तत्सत्यमन्नमृतो जीवो विश्वः कतमस्वयम्भुर्ब्रह्मैतदमृत एष पुरुष एष भूतानामधिपतिर्ब्रह्मणः सायुज्यगोहलोकतामाप्नोच्चेतासामे
पुंसायुज्यपुंसाश्वितागुं समानलोकधामाप्नोति य एवं वेदेत्युपनिषदो घृणिः सूर्य आदित्यो न प्रभावात्यक्षरम् मधुक्षरम् विदद्रसम् सत्यम् वैदद्रसमापो ज्योतिरसोऽमृतम् ब्रह्म भूर्भुवस्सुवरो ओम हिरण्यपात्रं मधोः पूर्णं ददाति सदव्यो धानीति एकदा ब्रह्मणोपहारति एकदैव यजमानायुष्टेजो दधाति नमः पार्वतीपतये हर हर महादेव ओम न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः परेण नाचं निहितं गुहायां विद्राजते तद्यतयो विशन्ति वेदांत विज्ञान सुनिश्चितार्थाः संन्यासयोगाद्यतयः शुद्धसत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ति सर्वे दात्रं विपापं परमेष्मभूतं यत्पुण्डरीकं कुलमध्यसत्कृस्थम् अत्राविलभ्रङ्गगणं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिरेवस्य यः परः स महेश्वरः यत्फलं परमेश्वरार्पणमस्तु। ओम तत्सत्।